શ્રી પરમાત્મને શ્રીમદ્ ભગવદ્ ગીતા અથેકાદશોધ્યાય આજે શ્રીમદ્ ભગવદ્ ગીતા અધ્યાય અગિયારમો વિશ્વરૂપ દર્શન યોગના શ્લોક ક્રમાંક પંદરથી અઠ્યાવીસ સુધી સંસ્કૃતમાં લઈશું અર્જુન ઉવાચ પશ્યામી દેવાંસ્તવ પશ્યાવ સર્વા भूतविशेषशङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषिंश्च सर्वानुरगांश्च दिव्यान् अनेकबाहू दरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तन्नमध्यन्नपुनस्तवादिम् पश्यामि विश्वेश्वरविश्वरूप गिरीटिनं गदिनैचक्रिणै च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वान्दुर्निरीक्षं समन्ताद् दीप्तानलार्कधृतिमप्रमेयम् त्वमाक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परन्निधानं त्वमव्ययशाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्य मनन्त शशिसूर्यनेत्रं पश्यामि त्वान्दीप्तहुतासवक्त्रं स्वतेजसा विश्वमिदं तपन्तं ध्यावापृथिवीयो हृदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भूतं रूपमुग्रन्तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घाविशन्ति केचिद् भीताः प्राञ्जलयो गृह्णन्ति स्वस्तितयुक्त्वा महर्षिषिद्धसङ्घास् स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्यो वसवो ये च साध्या विश्वेश्विनो मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपम महत्ते बहुवक्त्रनेत्र महाबाहो बहुबाहो रूपाद बहुदर बहुद्रोष्ट्वा कराल दृष्ट्वा लोका प्रव्यथिता नभस्पृशन दीप्तमनेकवर्णम व्यात्तानन्दितविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिन्न विन्दामिशमयी च विष्णो दंष्ट्राकराला निचते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीदेवेश जघन्निवास अमी चत्वान् दृष्टराष्ट्रस्य पुत्रास् सर्वे सहैवावनिपालसङ्घैः पुत्रस्तथासौ सःस्मदीयैरपि योद्धमुख्यै वक्त्राणि इत्येत्त्वरमाणाविशन्ति दंष्ट्राकरालानि भयानकानि केचिद् दशनान्तरेषु सन्दृश्यन्ते चुणितैरुतमाङ्गैः યુગા સમદ્રમેવા વિમુખાદ્રવંતી તથાકવિરા વિશાંતિ વિજ્વલની શ્રીકૃષ્ણાપણમસ્તુ સર્વિ ભાવથી જય શ્રી કૃષ્ણ રાધે રાધે હરિઓમ તત્સ જય ગુરુદેવ દત્ત જય સ્વામિનારાયણ જય માતાજી નમ પાર્વતીપતિ હર હર મહાદેવ હર સિદ્ધેશ્વર મહાદેવની જય સર્વનુકલ્યાણ થાઓ કલ્યાણ થાઓ